ॐ गं गुरुभ्यो नमः। ॐ गं गणपतये नमः। ॐ सं सरस्वत्यै नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पदये नमः। संसारसागरे मग्नं दीनं मां करुणानिधे कर्मग्राहग्रहीताङ्गं माम् उद्धर भवार्णवात्। द्वादश सर्ग रावणादिविवाहम्। राक्षसेन्द्रोऽभिषिक्तस्तु भ्रातृभ्यां सहितस्तदा तदप्रधानं राक्षस्य भगिन्या समचिन्तय स्वसारं कालकेयाय दानवेन्द्राय राक्षसीं ददौ शूर्पणगां नाम विद्युज्जिह्वाय नामदा अदद्दत्त्वा स्वयं राक्षो मृगया मदते स्म तत्रापश्यत् ततो रामामयं नाम निदेसुदं कन्या सहायं तं दृष्ट्वा दशग्रीवो निशाचर अभृच्छत् को भवानेगो निर्मानुष्य मृगे वने अनया मृगशाभाक्ष्या किमर्थं सह तिष्ठसि मयस्त्वदा ब्रवीदाम पृच्छन्दं तं निशाचरं श्रूयतां सर्वमाख्यास्ये यदा वृत्तमिदं मम हेमा नामाप्सरा ताद श्रुतपूर्वाय दिद्वयं देवदैर्मम सा दत्ता पौलोमी वशदक्रदो तस्यां सक्तमनास्तादा दशवर्षशदान्यहम् सा च दैवदकार्येण गतावर्षाश्चतुर्दश तस्या कृते जहेमाय सर्वं हेममयं पुरम् वैजवैदूर्य चित्रं जामायया निर्मितं मया तत्राहमवसं दीनस्तया हीनसुदुःखिता तस्मात् पुरुदुहितरं गृहीत्वा वनमागത यं ममात्मजा राजंस्तस्या कुक्षौ विवर्तिताम् भर्तारमणया सार्धमस्या प्राप्तोऽस्मि मार्गितुं कन्यापितृत्वं दुःखं हि सर्वेषां मानकाङ्क्षिणां कन्या हि द्वे कुले नित्यं संशये स्थाप्य निष्ठति पुत्रद्वयं ममाप्यस्यां भार्यायां सम्बभूवः मायावी प्रथमस्ताद दुन्दुभिस्तदनन्दरा एवं ते सर्वमाख्यातं यदा तत्त्वेन पृच्छताम् त्वामिदानीं कथं तात जानीयां को भवानिति एवमुक्तं दुरतद्रक्षो विनीतमदिमिदमब्रवीन् अहं पौलस्त्यतनयो दशग्रीवश्च नामद मुनेर्विश्रवसो यस्तु तृतीयो ब्रह्मणो भवन् एवमुक्तस्तदा राम राक्षसेन्द्रेण दानव महर्षेस्तनयं ज्ञात्वा मयो हर्षमुपागदाम् दातुं दुहितरं तस्मै रोचयामास यत्र वै करेण तु करं तस्य ग्राहयित्वा मनस्तदाम् प्रहसन् प्राह दैत्येन्द्रो राक्षसेन्द्रमिदं वज इयं ममात्मजा राजन् हेमयाप्सरसा धृता कन्या मन्दोदरी नाम पत्न्यर्थं प्रतिगृह्यतं बाणमित्येव तं राम दाशग्रीवोऽभ्यभाषदाम् प्रज्वाल्य तत्र चैवाग्निमगरोत्पाणिसङ्ग्रहं सहितस्य मयो रामाशाभाभिज्ञस्त तपोधनात् विदित्वा तेन सा दत्ता तस्य पैतामहं कुलम् अमोघं तस्य शक्तिं च प्रददौ परमाद्भुतं परेण तपसा लब्धां जग्नीवां लक्ष्मणं यया एवं स्वीकृतदारो वै लङ्काया ईश्वरप्रभुं गत्वा तु नगरीं भार्ये भ्रातृभ्यां समुपाहरन् वैरोचनस्य दौहित्रीं वज्राल्येदी नामदां तां भार्यां कुम्भकर्णस्य रावणः समकल्पयत् गन्धर्वराजस्य सुधां शैलूषस्य महात्मना सरमां नाम धर्मज्ञं लेभे भार्यां विभीषण तीरे तु सरसो वैतु
संजज्ञे मानसस्य हीं सरस्तदा मानसं तु ववृदे जलदागमे मात्रा तु तस्य कन्याया स्नेहेनाक्रन्दितं वचां सरोमावर्धये स्वेदि तदसा सरमाभवत् एवं ते कृतधारा वैरेमिरे तत्र राक्षसा स्वां स्वां भार्या उपागम्य गन्धर्वा इव नन्दने ततो मन्दोदरी पुत्रं मेघनादमजीजन स एष इन्द्रजिन्नाम युष्माभिरभिधीयते जातमात्रेण हि पुरुष्पुरा तेन रावणसूनूनाम् तदा सुमहान्मुक्तो नादो जलधरोपम जडीकृता जसालङ्गा तस्य नादेन राघवाम् पिता तस्य करोन्नाम मेघनाद इति स्वयं सोवर्तत तथा राम रावणान्त पुरे शुभे रक्ष्यमाणो वरस्त्रीभिश्चन्न काष्ठैरिवानला मातापित्रोर्महाहर्षजनयन् रावणात्मजाम् इत्यर्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे रावणादिविवाहो नाम द्वादशः सर्गा।